ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वम् अस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंधारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् वृषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण षष्ठस्कन्ध चतुर्दशोऽध्यायः। वृत्रासुरर पूर्वजन्मचरितम्। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमं कल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। परीक्षित उवाच रजस्तमः स्वभावस्य ब्रह्मन् वृत्रस्य पाप्नः नारायणे भगवती कथमासीत् दृढा मतिः। देवानां शुद्धसत्त्वानां ऋषीणां च मलात्मनां भक्तिर्मुकुन्दचरणे न प्रायेणोपजायते। रजोभिः समसंख्याता पार्थिवैरिह जन्तवः तेषां ये केचन हन्ते श्रेयो वै मनुजादयः। प्रायो मुमुक्षुवस्तेषां केचनैव द्विजोत्तमं मुमुक्षूणां सहस्रेषु कश्चिन्मुच्येत सिद्ध्यति। मुक्तानामपि सिद्धानां नारायणपरायण सुदुर्लभ प्रशान्तात्मा कोटिष्वपि महामुने। वृत्रस्तु स कथं पापः सर्वलोकप्रतापनः इत्थं दृढमतिः कृष्णम् आसीत् संग्रामोल्बणे। अत्र न संशयो भूयां शत्रुं कौतूहलं प्रभो जः पौरुषेण समरे सहस्राख्यम् अतोषयत्। सुत उवाच परीक्षितोऽथ सम्प्रश्नं भगवान् बादरायणि निशम्य श्रद्धधानस्य प्रतिनन्द्य वचो ब्रवीत्। श्रीशुक उवाच
शृणुष्व वहितो राजन् इतिहासम् इमं यथा श्रुतं द्वैपायनमुखान् नारदात् देवलादपि आसीत् राजा सार्वभौमः शूरसेनेषु वै नृपः चित्रकेतुर् इति ख्यातो यस्यासीत् कामधुग्मही तस्य भार्या सहस्राणि दशाभवन् सन्तान कस्यापि रूपो न लेभे तासु सन्ततिम् रूपोदार्य वयोजन्म वैद्यैश्वर्य स्यादिभिः सम्पन्नस्य गुणैः सर्वे चिन्तावन्द्यापतेरभूत् न तस्य सम्पदः सर्वा महिष्यो वामलोचना सार्वभौमस्य भुश्चेयम् अभवन् प्रीतिहेतवः तस्यैकदा तु भवनम् अङ्गिरा भगवान् ऋषि लोकानुचरत चरणेत्तानु आगच्छत् यदृच्छया तं पूजयित्वा विधिवत् प्रत्युत्थानार्हणादिभिः कृतातिथ्यम् उपासीदत् सुखासीनं समाहितः महर्षिं तमुपासीनं प्रश्रयावनतं खितौ प्रतिपूज्य महाराज समाभासेदमब्रवीत् अङ्गिरा उवाच अपि तेनोमयं स्वस्ति प्रकृतीनां तथात्मनः यथा प्रकृतिभिर्गुप्तः पुमान् राजापि सप्तभिः आत्मानं प्रकृतिस्पृद्धा निधाय श्रेयोप्नुयात् राज्ञा तथा प्रकृतयो नरदेवाहिताजयः अपि दारः प्रजामात्यः भृत्यः सेनोत्तमन्त्रिणः पौराजानपदा भूपा आत्मजा वशवर्तिनः यस्यात्मानो वशश्चित् स्यात् सर्वे तद्वशगा इमे लोकाः सपाला गच्छन्ति सर्वे बलिमतन्द्रिताः आत्मनः प्रीयतेनात्मा परतः स्वत एव वा लक्ष्ययेत् लब्धकामं त्वां चिन्तया सबलं मुखम् एवं विकल्पितो राजन् विदुषा मुनिनापि स प्रश्रयावनतोभ्याः प्रजाकामस्ततो मुनिम् चित्रकेतुरुवाच भगवन् किं न विदितं तपोज्ञान समाधिभिः योगिनां ध्वस्तपापानां बहिरन्तः शरीरसु तथापि पृच्छतो ब्रूयं ब्रह्मणात्मनि चिन्तितं भवतो विदुषश्चापि चोदितस्त्वदनुज्ञया लोकपालैरपि प्रार्थ्या साम्राज्यैश्वर्यसम्पदः न नन्दयन्तं प्रजं मां क्षुत्रुड्कामम् इवापरे ततः पाहि महाभाग उर्वैः सह गतं तमः यथा तरे मधुस्तारं प्रजया तत् विधेहिनः श्रीशुकोवाच इत्यर्थतः स भगवान् कृपालु ब्रह्मणसुतः श्रपयित्वा चरुं त्वाष्ट्रं तुष्टाराम् अजजद्विभुः ज्येष्ठा श्रेष्ठा च राज्ञो महिषीणां च भारत नाम्ना कृतद्युतिस्तस्यै यज्ञोच्छिष्टम् अदाद्विजः अथाह नृपतिं राजन् भवितैकस्तवात्मज हर्षशोकप्रदस्तुभ्यम् इति ब्रह्मसुतो जजौ सापि तत्प्रासनादेव चित्रकेतोरधारयत् गर्भं कृतद्युतिर्देवी कृत्तिका श्लोरिवात्मजम् तस्या अनुदिनं गर्भः शुक्लपक्ष इवोडुपः बभ्रुधे सुरसेन सतेजसा शनैकर्नृपः अथ कालोपावृत्ते कुमारः समजायत जनयन्
सुरसेनानां शून्यतां परमामूलम्। हृष्टो राजा कुमारस्य स्नातः शुचिरलङ्कृतः वाचयित्वा शिशु विप्रैः कारयामास जातकम्। तेभ्यो हिरण्यरजतं वासांस्याभराणि न ग्रामान् हयान् गजान् प्रादात् धेनूनामोन् अवृद्धानि षट्। ववर्ष काममन्येषां पर्जन्य इव देहिनां धन्यं यशस्यम् आयुष्यं कुमारस्य महामनः। पृष्ठलब्धेथे राजर्षे तनयेत् अनुदीनं पितुः यथा विश्वस्य पृष्ठाप्ते धने स्नेहो न वर्धत। मातुस्त्वतितरां पुत्रे स्नेहो मोहो समुद्भव कृतद्यूते सपत्नीनां प्रजाकामोऽञ्जुरोऽभवत्। चित्रकेतुरतिप्रीतिर्यथा दारे प्रजावती न तथान्येषु संगङ्गे बालं लालयतोऽन्वयम्। ताः पर्यतत्पन्नात्मान् गर्हयन्तो भ्यसयया आनपत्येन दुःखेन राज्ञो नादरणेन च। धीगप्रजां स्त्रियां पापां पत्युश्चागृहसंवतां सुप्रजाभिः सपत्नीभिर्दासीमिव तिरस्कृतां। दासीनां को नु सन्तापः स्वामिनः परिचर्यया अभिक्षं लब्धमानानां दास्यादासीव दुर्भगा। एवं सन्दह्यमानानां सपत्न्याः पुत्रसम्पदा राज्ञो सम्मतवृत्तिनां विद्वेषो बलवानभूत्। विद्वेष नष्टमतयः स्त्रियो दारुणचेतसः गरं ददुः कुमाराय दुर्मर्षा नृपतिं प्रति। कृतद्युतिरजानन्ति सपत्नीनामोघं महत् सुप्त एवेति संचित्य निरीक्ष्य व्यचरद्गृहे। शयानं शुचिरं बालम् उपधार्य मनीषिणि पुत्रम् आनय मे भद्रे इति धात्री यचोदयत्। सा शयानमुपव्रज्य दृष्ट्वा चुत्तारलोचनं प्राणेन्द्रियात्महिस्त्यक्तं हतास्मित्य पतद्भुविः। तस्यास्तदाकर्ण्य भृशातुरं स्वरं दन्त्या कराभ्यामुरकोच्चकैरपि प्रविश्य राज्ञी तुरयान्त्वदान्तिकं ददर्श बालं सहसा मृतं सुतं। पपात भूमौ परिवृद्धया शुचा मुमोह विभ्रष्ट शिरोरुहाम्भरा। ततो नृपान्तपुरवर्तिनो जना नराश्च नार्यश्च निशम्य रोदनम्। आगत्य तुल्यव्यसना सुदुःखिता स्ताश्च बेलिकं रुरुदु कृतासगः। श्रुत्वा मृतं पुत्रं लक्षितान्तकं विनष्टदृष्टिः प्रपतन् स्खलन् पथि। स्नेहानुबन्धैः जितया शुचाभृशं विमूर्छितो नु प्रकृतिर्द्विजर्वृतः। पपातबालस्य सपादमूले मृतस्य विश्वस्त शिरोरुहाम्बर। दीर्घं श्वसन् बाष्पकुलोपरा कलाप रोधतो निरुद्धकण्ठो न शशाकभाषितुम्। पतिं निरीक्ष्योर्शुचार्पितं तदा मृतं च बालं सुतमेकसन्ततिं। जनस्य राज्ञी प्रकृतेश्चतुर्भुजं सती दधाना बिललापतित्रता। स्तनद्वयं कुङ्कुमगन्धमण्डितं निषिञ्चति साञ्चनबाष्पबिन्दुभिः। विकीर्य केशान् विगलत्स्रजः सुतं सुशोचचित्रं पुररीव सुस्वरम्। ओहो विधात त्वमतीव बालिशो दस्तात्मसृष्टिः प्रतिरूपमिहसे। पुरेणुजीवत्य परस्य जामृतिर्विपर्ययश्चेत्त्वम् असि ध्रुवः परः। न हि क्रमश्चेद्य मृत्युजन्मनो शरीरिणामस्तु तत्त्वकर्मभिः। जः स्नेहपाशो निजसर्गवृद्धये
स्वयं कृतस्ते तमिमं बिभ्रस्तसे त्वां तात नार्हसि च मां कृपाणामनाथां त्यक्तुं विचक्रपितरं तव शोकतप्तम् अञ्जस्तरेम भवता प्रजा दुस्तरं यत् ध्वन्तं न जाह करुणेन जमेन दूरम् उत्तिष्ठतात इमे शिशवो वयस्या स्वामाह्वयन्ति नृपनन्दनसंवियुक्तम् सुप्तस्थिरं यशनया च भवान् परितो भुङ्क्ष्वः स्तनं पिब शुचो हरः न शोकानाम् नाहं तनूजददृशे हतमङ्गलाते मुग्धस्मितं मुदितवीक्षणमानवाब्जम् किं वा गतस्य पुनरन्नम् अयन्नलोकं नीतो घृणेन न शृणोमि गलागिरस्ते श्रीशुक उवाच विलपन्त्यामृतं पुत्रम् इति चित्रविलापनैः चित्रकेतुर्भृशं तप्तो मुक्तकण्ठोरुरोधः तयोर्विलपतः सर्वे दम्पत्यो तदनुव्रताः रुरुदः स्म नरा नार्य सर्वमासीदचेतनम् एवं कस्मलमापन्नं नष्टसङ्गमनायकं ज्ञात्वा अङ्गिरा नाम मुनिराज अगामसनारदः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतुर्विलापो नाम चतुर्दशोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोष न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।